पितामहः यज्ञो यज्ञपतिर्विज्वा यज्ञांगो यज्ञवाहनः यज्ञभृत् यज्ञकृत् यज्ञी यज्ञभुक् यज्ञसाधनः यज्ञान्तकृत् यज्ञगुह्यम् अन्नमन्नाद एव च आत्मयोनिस्वयं जातो वैखानः सामगायनः देवकीनन्दनस्रष्टा क्षितिसपापनाशनः शङ्खबृन्नन्दकी चक्री आङ्घधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः श्रीसर्वप्रहरणायुध ॐ नमः इति वनमाली गदी साङ्ग्री शङ्खी चक्री च नन्दकी श्रीमन्नारायणोर्विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गदी साङ्ग्री शङ्खी चक्री च नन्दकी श्रीमन्नारायणोर्विष्णुर्वासुदेवोऽभिरक्षतु इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्र